रुद्र कवचम फ्रॉम स्कंद पुराण। अथ श्री रुद्र कवचम। ओम अस्य श्री रुद्र कवच स्तोत्र महामंत्रस्य दुर्वास ऋषिः अनुष्ठुप छंदः त्रयंबक रुद्रो देवता प्राम बीजं श्रीं शक्तिः क्रीं कीलकं मम मनसोभीष्ट सिद्ध्यर्थे जपे विनियोगः क्रामित्यादिशब्भीजै षडंगं यासकः ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खंगं परशुमभयदं दक्षभागे महंतं नागं पाशं च घंटां प्रलयहुतवकं सांकुशं वामभागे नानालंकारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वास उवाच प्रणम्य शिरसा देवं स्वयंभू परमेश्वरं एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अंगप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा। रुद्रो मे जाग्रद पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वर पातु ललाटं नीललोहितः नेत्रयोत्रयंबग पातु मुखं पातु महेश्वरः कर्णयो पातु मे शंभुनासिकायां सदाशिवः वागीश पातु मे जिह्वां ओष्टौ पात्वम्बिकापतिः श्रीकंठ पातु मे ग्रीवां बाहौ चैव पिनाकधृत् हृदयं मे महादेव ईशरो व्यासनान्तरं नाभिं कटिं च वक्षश्च पातु सर्वं उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु मेश्वरो गात्राणि च यथाक्रमम् वज्रं च शक्तिदं चैव पाशां कुशधरं तथा घंटशूलधरा नित्यं रक्षतु त्रिददेश्वरः प्रस्थानेषोपदे चैव वृक्षमूले नदीतटे संध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णाधत कालेषु दुहिन ध्रुमकंटके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद् रुद्रकवचं पवित्रं पापनाशनं महादेव प्रसादेन दुर्वास मुनिकल्पितं ममाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परम आरोग्यं पुण्यमायुष्य वर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थे लभते कन्यां नभते विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक पाशं खंगांग दिव्यास्त्रं त्रिशूलं रुद्रमेव च।
नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रु मध्ये सभा मध्ये ग्राम मध्ये गृहांतरे गमने गमने चैव त्राहि मां भक्तवत्सल त्वं चित्त्वमादि तत्सैव त्वं बुद्धिस्त्वं परायणम् कर्मणा मनसा चैव त्वं बुद्धिश्च यथात् सदा सर्वज्वरभयं छिन्द सर्वशत्रुन्निवत्रयाय सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छत्यो नमः इति स्कन्दपुराणे दुर्वास प्रोक्तं रुद्रकवचं सम्पूर्णम् दि पवर्फुल् रुद्रकवचम् ए ग्रेट् आर्मर् डेडिकेटेड् टु लार्ड् शिवा ए ब्रीफ् सम्मरी रुद्रकवचम् बै सेज् Durvasa is addressed to Rudra of Trambaka. Om is the root, Hrim is the power, Kreem is the nail, and this is being chanted to fulfill the desires of my mind. I salute to the Lord of Parvati, who wears the moon on his crown, who carries on his right hand Shulam, who carries on his left a snake, and who wears different types of ornament and has the color of crystal. Then, after saluting by the head, the god who is the god of gods, the one who goes everywhere and who protects everyone, then one by one, how Lord Rudra protects each and every part of our body is the meaning that follows. Then, he who wants knowledge, if they recite this Rudra Kamcham, would get it. If they want wealth, if they want to get a proper good wife, if they don't want to have any fear, those who do not have a son, who want salvation, everything will be granted by Lord Rudra, Shiva, who is the protector for everyone. Then, Durvasa Muni is telling that after removing all enemies and removing all diseases, if they recite or listen to this Rudra Kavacham, would go to the land of Rudra or go to Rudra Loka. This is a brief summary of the Rudra Kavacham from Skanda Purana by Durvasa Rishi. Om Namah Shivaya, Shri Gurubhyo Namaha.